नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः द्वादिप्रकरण पाठे अद्य 63तमे पाठे वयं संगताः स्मः। विगते पाठे कूक वृक आदाने एतयोः धातुओः रूपाणि उक्तानि। तदनन्तरम् अग्रे चक तृप्तौ प्रतिघाते च अयं धातुः वर्तते। चक धातुः अस्ति, तृप्तौ अर्थे अस्ति, प्रतिघाते अर्थेपि अस्ति। प्रतिघातः प्रतिहननम्, आघातः। चक धातोः लटि रूपाणि चकते, चकेते, चकन्ते, चकसे, चकेते, चकद्वे, चके, चकावहे, चकामहे। लिटि धातोर्द्वित्वे हलादिशेषे अत्र एत्वाभ्यास लोपौ भवतः। अतः एक हल मध्ये नादेशादिर् लिटि असंयुक्त हल मध्यस्थः अकारः वर्तते चक इत्यत्र। पूर्वम् अपि चकारः असंयुक्तः, परः अपि ककारः असंयुक्तः। तयोः असंयुक्तयोः हलोः मध्ये वर्तते अकारः, तस्य हेत्वं भवति। अभ्यासस्य च शब्दस्य लोपो भवति। अत्र लण् निमित्तादेशादिकं न भवति। चकारस्य अभ्यासे चर्च इति भवति चर्त्वं, चर्त्वे कृते चकारस्य चकार एव भवति। अतः वैरूप्य संपादकः आदेशो नास्ति। तत्र आदेश शब्देन वैरूप्य संपादकः आदेश एव गृह्यते। शश ददयोः निषेध सामर्थ्यात् न शश दद वादिगुणानाम् इति सूत्रेण शशेः ददेः एत्वाभ्यास लोपयोः निषेधः क्रियते। यदि अवैरूप्य संपादकः अपि आदेशः गृह्येत तदा तु शकारस्य चर्त्वे शकारे, दकारस्य जस्त्वे दकारे आदेशे जाते एत्वाभ्यास लोपौ नैव प्राप्नुतः। तदा किमर्थं निषेधः क्रियते? तेन निषेधेन ज्ञाप्यते यत् अत्र सूत्रे आदेशः वैरूप्य संपादकः एव क्रियते। अतः अत्र एत्वाभ्यास लोपो भवतः तेन लिटि रूपाणि भवन्ति। चेके, चेकाते, चेकिरे, चेकिषे, चेकाते, चेकित्वे, चेके, चेकिवहे, चेकिमहे। अद्य तु बहूनि चेकानि एकत्रितानि भवद्भिः। लुटि चकिता, चकितारौ, चकितारः, चकितासे, चकितासाते, चकिताद्वे, चकिताहे, चकितास्महे, चकितास्महे। लिटि चकिष्यते, चकिष्येते, चकिष्यन्ते, चकिष्यसे, चकिष्येते, चकिष्यद्वे, चकिष्ये, चकिष्यावहे, चकिष्यामहे। लोटि चकतां, चकेतां, चकन्तां, चकस्व, चकेतां, चकध्वं, चकै, चकावहै, चकामहै। लङि अचकत, अचकेतां, अचकन्त, अचकथा, अचकेतां, अचकध्वं, अचके, अचकावहि, अचकामहि। विधिलिंगि चकेत, चकेयातां, चकेरन्, चकेथाः, चकेयाथां, चकेत्वं, चकेय, चकेवहि, चकेमहि। आशीर्लिंगि चकिशिष्ट, चकिशीयास्तां, चकिशीरन्, चकिशिष्ठाः, चकिशीयास्तां, चकिशीत्वं, चकिशीय, चकिशीवहि, चकिशीमहि। लुङि अचकिष्ट, अचकिषातां, अचकिषत,
अचकिष्ठाः अचकिषाताम् अचकिध्वम् अचकिध्वम् अचकिषि अचकिष्वहि अचकिष्महि लृङि अचकिष्यत अचकिष्येताम् अचकिष्यन्त अचकिष्यथा अचकिष्येताम् अचकिष्यध्वम् अचकिष्ये अचकिष्यावहि अचकिष्यामहि। अग्रे अनेकेषां धातूनां समूहः वर्तते। सर्वे धातवः गत्यर्थाः सन्ति। धातवः सन्ति ककी वकी श्वकी त्रकी ढौक्री त्रौक्री श्वश्क मश्क टिक्री टीक्री तिक्री तीक्री रवि लघि रघि रघि लघि गत्यर्थाः। गतौ अर्थे एते सर्वे धातवः वर्तन्ते। प्रतिलकारम् एतेषां धातूनाम् एकैकं रूपम् उच्यते। अन्यानि रूपाणि स्वयं ऊहनीयानि। यथा प्रथमः ककी धातुः वर्तते। इदित् अस्ति इदित्वात् नुमागमे कंक धातुः जायते। अस्य लटि कंकते लिटि च कंके लुटि कंकिता लृटि कंकिष्यते लोटि कंकताम् लङि अकंकत विधिलिङि कंकेत आशीर्लिङि कंकिशिष्ट लुङि अकंकिष्ट लृङि अकंकिष्यत। तथैव वकि धातुः अस्ति। अयं पूर्वम् अपि गतः कौटिल्ये अर्थे वकि कौटिल्ये वङ्कते आत्मनेपदी तत्रापि आसीत् अत्रापि आत्मनेपदी अस्ति। अर्थभेदात् पुनः पाठः कृतः अस्ति। इदित्वात् नुमागमे वङ्क धातुः भवति। तस्य रूपाणि लटि वङ्कते लिटि ववङ्के लुटि वङ्किता लिटि वङ्किष्यते लोटि वङ्कताम् लङि अवङ्कत विधिलिङि वङ्केत आशीर्लिङि वङ्किशिष्ट लुङि अवङ्किष्ट लृङि अवङ्किष्यत। श्वकि धातोः इदित्वात् नुमागमे श्वङ्क धातुः भवति। लटि श्वङ्कते लिटि शश्वङ्के लुटि श्वङ्किता लृटि श्वङ्किष्यते लोटि श्वङ्कताम् लङि अश्वङ्कत विधिलिङि श्वङ्केत आशीर्लिङि श्वङ्किशिष्ट लुङि अश्वङ्किष्ट लृङि अश्वङ्किष्यत। त्रकी धातुः अस्ति। इदित्वात् नुमागमे त्रङ्क धातुरूपं जायते। लटि त्रङ्कते लिटि तत्रङ्के लुटि त्रङ्किता लृटि त्रङ्किष्यते लोटि त्रङ्कताम् लङि अत्रङ्कत विधिलिङि त्रङ्केत आशीर्लिङि त्रङ्किशिष्ट लुङि अत्रङ्किष्ट लृङि अत्रङ्किष्यत। ढौक्री अयं धातुः ऋदित् वर्तते। अस्य फलं तु पूर्वम् उक्तमेव पौनः पुन्येन। ढौक् धातोः रूपाणि लटि ढौकते लिटि डुढौके। ढौक् इत्यस्य द्वित्वे ढौक् ढौक् पूर्वस्य अभ्यास संज्ञायाम् अलादिशेषे ढौ ढौक्। ढौ इत्यस्य ह्रस्वे एचैक् ह्रस्वादेशे इत्यनेन औकारस्य ह्रस्वे उकारे ढू ढौक् ढकारस्य अभ्यासे चर्च इति जस्त्वे डकारे ढूढौक इति रूपं भवति। तत्र प्रत्यययोगे ढूढौके इत्यादीनि रूपाणि भवन्ति। लुटि ढौकिता लृटि ढौकिष्यते लोटि ढौकताम् लङि अढौकत विधिलिङि ढौकेत आशीर्लिङि ढौकिशिष्ट लुङि अढौकिष्ट लृङि अढौकिष्यत।
अग्रे वर्तते त्रौक्री धातुः अयमपि रिदित् वर्तते लटि त्रौकते लिटि तुत्रौके लुटि त्रौकिता लिटि त्रौकिष्यते लोटि त्रौकतां लङि अत्रौकत विधिलिङि त्रौकेत आशीर्लिङि त्रौकिशीष्ट लुङि अत्रौकिष्ट लृङि अत्रौकिष्यत। अग्रे श्वष्क धातुः वर्तते अयं शोपदेशः अस्ति धात्वादेः श्रः सः इत्यनेन आदेः षकारस्य दन्त्यादेशः प्राप्तः अस्ति तस्य निषेधो भवति वार्तिकेन निषिध्यते षत्वम् अग्रे वार्तिकम् उच्यते शुभ धातु ष्ठिवु श्वष्कतीनां सत्व प्रतिषेधो वक्तव्यः। शुभ धातु सुबंत प्रकृति का है ये धातवो भवन्ति सुबंतेभ्यो पदेभ्यो सुप आत्मने सुबंतेभ्यो पदेभ्यः सुप आत्मने सुप आत्मनः क्यच इत्यादिभ्यः अनेकेभ्यः सूत्रेभ्यः अनेके प्रत्ययाः भवन्ति तेषु प्रत्ययेषु कृतेषु त्यजाद्यन्तानां सनाद्यन्ता धातवः इति धातुसंज्ञा भवति यथा आत्मनः पुत्रम् इच्छति पुत्रीयति पुत्रीय इति धातुः त्यजन्तः नाम धातुः अस्ति अयमेव शुभ धातुः अपि कथ्यते। तत्र यदि आदिः षकारः भवति मूर्धन्यः तस्य षकारस्य षत्वं न भवति तस्य निषेधः अनेन वार्तिकेन क्रियते यथा षण्ढीयति षण्ढं करोति आचष्टे वा षण्ढीयति तत्र षकारस्य मूर्धन्यस्य दन्त्यादेशो न भवति धात्वादेः शः इति प्राप्तं सत्वं तस्य निषेधः वार्तिकेन अनेन क्रियते। तथैव ष्ठिबु धातुः वर्तते ष्ठिबु निरसने ष्ठीवति तत्रापि आदिः षकारः मूर्धन्यः वर्तते तस्य धात्वादेः शः सः इति दन्त्यादेशः प्राप्तः तस्यापि निषेधः क्षम्यताम् अनेन क्रियते। शुभ धातु ष्ठिबु ष्ठिबु धातोः षकारस्य सत्वं न भवति अतः ष्ठीवति इत्येव रूपं भवति। तथैव अस्य श्वष्क धातोः अपि धात्वादेः शः इति प्राप्तस्य सत्वस्य अनेन वार्तिकेन निषेधो भवति अतः प्रयोगदेशे मूर्धन्यः एव षकारः आदिः श्रूयते श्वष्कते इति लटि रूपं भवति। एवं लिटि शश्वष्के लुटि श्वष्किता लृटि श्वष्किष्यते लोटि श्वष्कतां लङि अश्वष्कत विधिलिङि श्वष्केत आशीर्लिङि श्वष्किशीष्ट लुङि अश्वष्किष्ट लृङि अश्वष्किष्यत। तदनम् अस्ति मस्क धातुः अत्र क्वचित् ग्रन्थे सकारः दन्त्यः क्वचित् च मूर्धन्यः पठ्यते पाठभेदेन भवतां ग्रन्थे दन्त्यः सकारः अस्ति भवतु दन्त्यो भवतु मूर्धन्यो वा भवतु अस्य धातोः लटि मस्कते लिटि ममस्के लुटि मस्किता लृटि मस्किष्यते लोटि मस्कतां लङि अमस्कत विधिलिङि मस्केत आशीर्लिङि मस्किशीष्ट लुङि अमस्किष्ट लृङि अमस्किष्यत। दन्त सकार मध्य पठितः यदि मूर्धन्य सकार मध्य अस्ति
तर्हि तथा पठितव्यम्। मस्क इत्यनन्तरं हाँ? अत्र तु वष्क अयमपि अस्ति। तत्रापि ग्रन्थे श्वष्क श्वष्क इति वारद्वयं लिखितं वर्तते। अत एव एकस्यैव रूपम् उक्तं। वष्क धातुः अपि अस्ति। वस्क धातोः रूपाणि लटि वस्कते लिटि ववस्के लुटि वस्किता लिटि वस्किष्यते लोटि वस्कतां लङि अवस्कत विधिलिङि वस्केत आशीर्लिङि वस्किशिष्ट लुङि अवस्किष्ट लृङि अवस्किष्यत। टिक्री धातुः वर्तते लघुपदः। लघुपदत्वात् उपधा गुणो भवति शबादिषु प्रत्ययेषु परतः। तर्हि लटि रूपं टेकते लिटि टिटिके लुटि टेकिता लृटि टेकिष्यते लोटि टेकतां लङि अटेकत विधिलिङि टेकेत आशीर्लिङि टेकिशिष्ट लुङि अटेकिष्ट लृङि अटेकिष्यत। अग्रे वर्तते टीक्री धातुः। अयं दीर्घोपधः। अतः अस्य उपधायाः ईकारस्य गुणो न भवति, लघुपधस्य गुणो भवति। अयं तु गुरुपधः अस्ति, दीर्घोपधः अस्ति। अतः लटि टीकते लिटि टिटीके लुटि टीकिता लृटि टीकिष्यते लोटि टीकतां लङि अटीकत विधिलिङि टीकेत आशीर्लिङि टीकिशिष्ट लुङि अटीकिष्ट लिङि टीकिष्यत। टीका अस्मात् एव धातोः जायते टीका। तट्टीका इति संधि प्रकरणे पठितं। तट्टीका तत् टीका तकारस्य ष्टुत्वेन टकारो भवति तट्टीका। चक्रिन् ढौकसे ढौकसे ढौक्री धातोः प्रयोगः तत्र वर्तते। अग्रे धातुः वर्तते टिक्री। अयमपि लघुपधः टिक्रीवत् तथैव रूपाणि उपधागुणे कृते लटि तेकते लिटि तिति तितिके लिटि तितिके लुटि तेकिता लिटि तेकिष्यते लोटि तेकतां लङि अतेकत विधिलिङि तेकेत आशीर्लिङि तेकिशिष्ट लुङि अतेकिष्ट लृङि अतेकिष्यत। अग्रे वर्तते तीक्री तथैव टिक्री टीक्रीवत् तिक्री तीक्री वर्तते। अयं दीर्घोपधः अतः उपधायाः गुणो न भवति। लटि तीकते लिटि तितीके लुटि तीकिता लृटि तीकिष्यते लोटि तीकतां लङि अतीकत विधिलिङि तीकेत आशीर्लिङि तीकिशिष्ट लुङि अतीकिष्ट लृङि अतीकिष्यत। अग्रे कः धातु वर्तते रघि इदित्वात् नुमागमे रंग इति भवति। लटि रंगते लिटि ररंगे लुटि रंगिता लृटि रंगिष्यते लोटि रंगतां लङि अरंगत विधिलिङि रंगेत आशीर्लिङि रंगिशिष्ट लुङि अरंघिष्ट लृङि अरंघिष्यत। लघि धातोः रूपाणि लटि लंघते लिटि ललंघे लुटि लंघिता लिटि लंघिष्यते लोटि लंघतां लङि अलंघत विधिलिङि लंघेत आशीर्लिङि लंघिशिष्ट लुङि अलंघिष्ट लृङि अलंघिष्यत। लंघने अर्थे अयं धातुः वर्तते। गति लंघनमपि गतिः अस्ति। उल्लङ्घ्य सिन्धोः सलिलं सलीलं
यः शोकवह्निं जनकात्मजाया आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। उल्लङ्घ्य स्तुतिः अस्ति भगवतः हनुमतः कुत्रास्ति इति न जाने स्मर्यते परम्परया परम्परया श्रुतं परम्परया स्मृतं यथा श्रुतं तथा स्मृतं। प्रसिद्धः श्लोकः वर्तते भगवतः हनुमतः स्तुतौ। यः लीलापूर्वकं समुद्रं लङ्घितवान् लङ्कां गत्वा भगवत्याः जगज्जनन्याः मातुः सीतायाः शोकं हृतवान् तेन शोकाग्निना एव लङ्कां ददाह। लङ्कादहने अग्निः कुतः आगतः? भगवत्याः मातुः सीतायाः यः शोकाग्निः तं शोकाग्निम् अगृह्णात् भगवान् हनुमान् अर्थात् सीतायाः शोकं न्यूनीकृतवान्। सीतायाः हृदये आशां सञ्चारितवान्। इदानीं भगवतः दूतः आगतः अग्रिमेषु दिनेषु भगवान् स्वयं आगमिष्यति मां च स्वीकरिष्यति इतः नेष्यति इति आशा जागरिता। यदा शोकः अपगतः केन शोकः अपहरितः? भगवता हनुमता अपहरितः। सः शोकः एव अग्निः। तेनैव अग्निना हनुमान् लङ्कां ददाह। अत्युत्तमाः भावाः सन्ति श्लोकस्य अर्थस्य। तत्र उल्लङ्घ्य इति प्रयोगः त्वा प्रत्यये लङ् धातोः लङ्घित्वा उत इति उपसर्गेण समासेन पूर्वे ल्यप् इति त्वः स्थाने लेवादेशो भवति। उल्लङ्घ्य इति रूपं वार्तिकं तु उक्तमेव। रूपाणि अत्रापि कानिचित् दत्तानि। कंकते डुढौके तुत्रौके कंकते लटि डुढौके ढोक्रि धातोः लिटि तुत्रौके त्रौक्रि धातोः लिटि अग्रे श्वष्कते एतत् दर्शयति यत् अत्र धात्वादेः शाशा इति सत्वस्य निषेधो जातः। शश्वष्के लिटि अपि अभ्यासेऽपि मूर्धन्यः शकारः उत्तरखण्डेऽपि मूर्धन्यः शकारः। अत्र तृतीयो दन्त्यादिः इत्येके ये धातवः पठिताः तेषु तृतीयः अस्ति श्वकी धातुः। तत्र तालव्यः शकारः अस्ति किन्तु एके आचार्याः वदन्ति तत्र सकारः दन्त्यः अस्ति स्वकी इति। लघि भोजन निवृत्तौ अपि लघि धातोः यथा गत्यर्थकः तथैव भोजन निवृत्त्यर्थकः अपि लङ्घनम् उच्यते भोजनाभावस्य कृते। यदि अस्वस्थता अस्ति प्रतिश्यायादि कारणात् तदा अद्य लङ्घनं कुर्वन्तु अर्थात् भोजनं न कुर्वन्तु इति गुरवः वदन्ति। पुराकाले एवं भवति स्म। ज्वरे आगते प्रतिश्याये आगते लङ्घनं कुर्वन्ति स्म उपवासं कुर्वन्ति स्म जनाः। भोजनं न कुर्वन्ति। एकस्मिन् दिने वा द्वयोः दिनयोः वा भोजनम् अकृत्वा तदेव लङ्घनं कृत्वा रोगशमनं कुर्वन्ति स्म। इदानीं तु न कुर्वन्ति। इदानीं तु औषधीनां भक्षणं फटाफट कुर्वन्ति। लघि भोजन निवृत्तौ अपि। अग्रे वर्तते अघि वघि मघि गत्याक्षेपे त्रयः धातवः गत्याक्षेपे गतेः आक्षेपः गत्याक्षेपः
आक्षेपो नाम निंदा, आक्षेपो निंदा, निंदा कुत्सा, कुत्सिते गमने अर्थे एते त्रयः धातवः सन्ति, निंदित गतौ अर्थे सन्ति। गतौ गत्यारम्भे च इत्यन्ये, अन्ये वदन्ति एते त्रयः धातवः गतौ अर्थे अपि सन्ति, गत्यारम्भे अर्थे अपि सन्ति। रूपाणि त्रयः अपि इदितः सन्ति, इदित्वात् नुमागमे अंग वंग मंग इति धातु रूपाणि जायन्ते। अंग धातुः लटि अंगते लिटि आनंगे अभ्यासे अत आदे इति अकारस्य दीर्घे तस्मान् नुट् दिहलः इति सूत्रेण धातोर् नुडागमे। आनंगे लिटि अंगिता, लुटि लुटि अंगिता, लिटि अंगिष्यते, लोटि अंगताम, लंगि आंगत, विधिलिंगि अंगेत, आशीर्लिंगि अंगिशिष्ट, लुंगि आंगिष्ट, लिंगि आंगिष्यत। वगि धातोः लटि वंगते, लिटि ववंगे, लुटि वंगिता, लिटि वंगिष्यते, लोटि वंगताम, लंगि अवंगत, विधिलिंगि वंगेत, आशीर्लिंगि वंगिशिष्ट, लुंगि अवंगिष्ट, लिंगि अवंगिष्यत। मंग धातोः लटि मंगते, लिटि ममंगे, लुटि मंगिता, लिटि मंगिष्यते, लोटि मंगताम, लंगि अमंगत, विधिलिंगि मंगेत, आशीर्लिंगि मंगिशिष्ट, लुंगि अमंगिष्ट, लिंगि अमंगिष्यत। अग्रे राग्री लाग्री द्राग्री सामर्थ्ये, सामर्थ्ये समर्थवत् भावे, समर्थवद् भावे एते त्रयः धातवः सन्ति, त्रयोऽपि ऋदितः सन्ति। राग धातोः रूपाणि लटि रागते, लिटि ररागे, लुटि रागिता, लिटि रागिष्यते, लोटि रागताम, लंगि अरागत, विधिलिंगि रागेत, आशीर्लिंगि रागिशिष्ट, लुंगि अरागिष्ट, लिंगि अरागिष्यत। लाग धातोः लटि लागते, लिटि ललागे, लुटि लाघिता, लिटि लाघिष्यते, लोटि लागताम, लंगि अलागत, विधिलिंगि लागेत, आशीर्लिंगि लाघिशिष्ट, लुंगि अलाघिष्ट, लिंगि अलाघिष्यत। द्राघ्रि धातोः लटि द्रागते, लिटि दद्रागे, लुटि द्रागिता, लिटि द्राघिष्यते, लोटि द्रागताम, लंगि अद्रागत, विधिलिंगि द्रागेत, आशीर्लिंगि द्रागिशिष्ट, लुंगि अद्राघिष्ट, लिंगि अद्राघिष्यत। द्राघ्री इत्यपि केचित्, द्राघ्री यथा वर्तते दकारादि तथैव दकारस्य स्थाने दकार पाठं मत्वा द्राघ्री इति वदन्ति। द्राघ्री आयामे च अर्थभेदः अस्ति। पूर्वं द्राघ्री सामर्थ्ये उक्तं, केचित् वदन्ति द्राघ्री आयामे च वर्तते। आयामः किं कः? आयामो दैर्घ्यं, दीर्घता, दीर्घी भावः। तत्र रूपाणि तु उक्तानि एव। अग्रे धातुः वर्तते श्लाघ्री कत्थने। पूर्वं ये अनुदात्तेतः धातवः उक्ताः ते कत्थन्ताः उक्ताः। सः कत्थ धातुः अन्तिमः श्लाघायाम् आसीत्, कत्थ श्लाघायां, कत्थते च कत्थे इत्यादि। अत्र अन्तिमः धातुः श्लाघ धातुः अस्ति कथने श्लाघायां। कथने अर्थात श्लाघायां, प्रशंसायां, श्लाघा प्रशंसा। अस्य धातोः रूपाणि सर्वाणि वक्तव्यानि। प्राचुर्येण प्रयोग विषयः अयम्। लटि श्लाघते, श्लाघेते, श्लाघन्ते, श्लाघसे, श्लाघेते, श्लाघध्वे, श्लाघे, श्लाघावहे, श्लाघामहे। लिटि शश्लाघे, शश्लाघाते, शश्लाघिरे, शश्लाघिषे, शश्लाघाते, शश्लाघिध्वे,
शश्लाघित्वे शश्लाघे शश्लाघिवहे शश्लाघिमहे लुटी श्लाघिता श्लाघितारौ श्लाघितारः श्लाघितासे श्लाघितासाते श्लाघिताद्वे श्लाघिताये श्लाघितास्महे श्लाघितास्महे लृटे श्लाघिष्यते श्लाघिष्येते श्लाघिष्यन्ते श्लाघिष्यसे श्लाघिष्येते श्लाघिष्यद्वे श्लाघिष्ये श्लाघिष्यामहे श्लाघिष्यामहे लंगी अश्लाघत अश्लाघे नहीं लोटी लोटी श्लाघताम श्लाघेताम श्लाघन्ताम श्लाघस्व श्लाघेताम श्लाघध्वम श्लाघै श्लाघावहै श्लाघामहै लंगी अश्लाघत अश्लाघेताम अश्लाघन्त अश्लाघथाः अश्लाघेताम अश्लाघध्वम अश्लाघे अश्लाघावहि अश्लाघामहि विधिलिंगी श्लाघेत श्लाघेयाताम श्लाघेरन् श्लाघेथाः श्लाघेयाताम श्लाघेत्वम श्लाघेय श्लाघेवहि श्लाघेमहि आशीर्लिंगी श्लाघिशिष्ट श्लाघिशीयास्ताम श्लाघिशीरन् श्लाघिशिष्ठाः श्लाघिशीयास्ताम श्लाघिशीध्वम श्लाघिशीय श्लाघिशीवहि श्लाघिशीमहि लुंगी अश्लाघिष्ट अश्लाघिशाताम अश्लाघिशत अश्लाघिष्ठाः अश्लाघिशाताम अश्लाघिशत अश्लाघिध्वम अश्लाघिध्वम अश्लाघिषि अश्लाघिष्वहि अश्लाघिष्महि लृंगी अश्लाघिष्यत अश्लाघिष्येताम अश्लाघिष्यन्त अश्लाघिष्यथाः अश्लाघिष्येताम अश्लाघिष्यत्वम अश्लाघिष्ये अश्लाघिष्यावहि अश्लाघिष्यामहि इति अनुदात्तेतः धातवः ये उक्ताः कवर्गीयान्ताः ते सर्वे द्विचत्वारिंशत् धातवः सम्पूर्णाः सञ्जाताः अग्रे परस्मैपदिनः सन्ति अतः परस्मैपदिनः 50 एतेषां रूपाणि अग्रिमेषु पाठेषु भवतु। ओम शांति शांति शांति।